पूजयामि। अस्तु, तर्हि ध्येयमन्त्रम् उक्त्वा आरभामहे। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। कृष्णाञ्जनी भगिनी, द्वितीयं श्लोकम्। म्यूट् मध्ये अस्ति। न श्रूयते। न श्रूयते। चिन्ता मास्तु, भवती तत् किं जातमिति पश्यतु। कृष्णार्जुनमहोदय, द्वितीयं श्लोकं वदति वा? अस्तु महोदय। संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहं, संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्। सम्यक्। मल्लिकार्जुनमहोदय, तृतीयं श्लोकम्। संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम्। अहमेव चतुर्थं श्लोकं वदामि। हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्ष्य न कुर्याम विश्वं शान्तिसमन्वितम्। अस्तु, तर्हि तत्र गतसप्ताहे यदा वयं मिलितवन्तः तत्र नूतन तत्र अंशः इत्युक्ते यथा इदानीं मल्लिकार्जुनमहोदय तत्र किञ्चित् सूचितवान् किल, छात्रेण छात्रैः तत्र तृतीय विभक्ति रूपाणि तत्र एकवचने बहुवचने तत्र इदानीं सः आरम्भं कृतवान् इति कृत्वा वयं किं कुर्मः, तत्र पेज् तत्र 50 तमः पुटः अस्ति किल, पेज् 50 अत्र एतत् स्वीकृत्य तत्र सर्वम् एकवचने अस्ति। तत्र वयं किं कुर्मः, तत्र एकवचने अस्ति, तत्र बहुवचने किं भवति इत्युक्ते उदाहरणं युतकम् इति अस्ति, वयं किं वदामः, युतकानि इति वदामः, अस्तु वा। शुनकः इति अस्ति, बहुवचनरूपं किं, शुनकाः। शुनकाः। पिपीलिका, पीलिकाः। पिपीलिकाः। गजः, गजाः गजाः। सिंहः, सिंहाः। सिंहाः सिंहाः, सिंहाः। अनन्तरं धेनुः, धेनवः इति भवति तत्र, अस्तु वा। धेनवः धेनवः। धेनुः, धेनवः। मक्षिका, मक्षिकाः। गर्धवः, गर्दभाः। गर्दभाः व्याघ्रः, व्याघ्राः अर्धोरुकम्, अर्धोरुकानि। अर्धोरुकाणि नकारः। काणि। माला, मालाः ऊरुकम्, ऊरुकाणि। ऊरुकानि ऊरुकम्, ऊरुकाणि। अनन्तरं गृहगोधिका, गृहगोधिकाः चोलः, चोलाः चोलाः। शाटिका, शाटिकाः पादांशुकं, पादांशुकं, पादांशुकानि। पादांशुकानि पादांशुकानि। तत्र तु नकारः, ताथ दाध न। शिरस्त्रं, शिरस्त्राणि शिरस्त्राणि, अत्र तु टाठ डाढ न। न अन्तर्युतकम्, अन्तर्युतकानि अन्तर्युतकानि, अत्र तु नकारः, ताथ दाध न। अन्तर्युतकानि। किम् किमर्थं? किमर्थम् इत्युक्ते तत्र अन्तर्युतकम् इति अस्ति किल, तत्र तु तकारः अस्ति, तकारः अस्ति मध्ये, तदर्थमेव। रेफः नास्ति। रेफः रेपः अस्ति तत्र, अन्तर् तत्र अस्ति। सन्धि सह रेफः अस्ति। न
सत्यं तद् भिन्नं, परन्तु भिन्नः नियमः अत्र किमर्थं न भवति इति। तत्र एक्सेप्शन तु तत्र किं जातं, मध्ये रेपः अस्ति, रेपात् परं यकारः अस्ति, उकारः अस्ति, अनन्तरं किम् अस्ति, तकारः अस्ति, तकारः। सो तकारः किं करोति, एतत् करोति तद् न निषेधः भवति तेन, तद् वयम् अनन्तरं पठामः, चिन्ता मास्तु। इदानीं व्याकरणविषये चिन्तयामश्चेत् तत्रैव मनः गच्छति। परन्तु अस्माभिः किं करणीयम् इत्युक्ते स्वाभाविकतया किं भवति तदर्थमेव किं करणीयं, तत्र नेत्रनिमीलनं कुर्वन्तु, अन्तर्युतकानि इति विना विचिन्त्य वदन्तु द्वित्रिवारं, किम् आगच्छति स्वाभाविकतया तद् शुद्धम्। अन्तर्युतकानि अन्तर्युतकानि तत् कुर्वन्तु भवन्तः एव अवगच्छन्ति। एकः प्रश्नः अस्ति, उरूकं पार्दांशकं किं भेदम्? तत्र पश्यतु, अस्तु अवगच्छामि। सो I think ऊरुकं पादांशुकं प्रायः one is a formal pant and one is the तत्र kind of पादांशुकं jet. नाम तत्र तत् एतत् भवति किल, पजामा, उरूकं ट्रौसर्स् तादृशं सम्यक् सम्यक् प्रायः। अहमपि न तत्र बहु एतद् न दत्तवान्, इत्युक्ते अवधानं न दत्तवान्। नाडः अस्ति पादांशकम्। ओके, अस्तु, इदानीं किं कुर्मः, इदानीं तु किम् उक्तवन्तः, तत्र रामः रामाः इति उक्तवन्तः इदानीं किल। इदानीं किं कुर्मः, रामं रामान् इति वदामः, अस्तु वा। युतकम् इति अस्ति, तत्र किं भवति, वयम् आरम्भे युतकं युतकानि, रामः रामाः तदपि वदामः, रामं रामान् इति नूतन रूपद्वयमपि वदामः। इत्युक्ते प्रतिपदं तत्र रूपचतुष्टयं वदामः। एकवचने रामः रामाः, पुनः रामं रामान् इति, तत्र एकवचने रामः, बहुवचने रामाः, पुनः एकवचने रामं, बहुवचने रामान् इति अस्ति। तत्र चत्वारि रूपाणि, तथा लिङ्गानुसारम् अत्र रूपाणि वदामः, अस्तु वा। अहम् आरम्भं करोमि, युतकं युतकानि, पुनः युतकं युतकानि। किमर्थं, नपुंसकलिङ्गपदं तत्र समानं भवति, युतकं युतकानि युतकं युतकानि, अस्तु वा। मल्लिकार्जुन महोदय, शुनकः शुनकः शुनकाः शुनकः शुनकः शुनकानि नो शुनकः शुनकाः शुनकं शुनकान्, रामः रामा रामं रामान्, तथा। द्वितीय विभक्ति एकवचने बहुवचने। एकवचन बहुवचन। अस्तु, कृष्णाञ्जलि भगिनी, पिपीलिका पिपीलिका पिपीलिकाः पिपीलिकां पिपीलिका पिपीलिकाः एव, तत्र सीताः इत्येव भवति, सीता सीताः, सीतां सीताः। कृष्णार्जुन महोदय, गजः गजः गजाः, गजं गजान् गजान्। मल्लिकार्जुन महोदय, सिंहः सिंहः सिंहाः सिंहं सिंहान्। सम्यक्। कृष्णाञ्जलि भगिनी, धेनुः धेनुः धेनवः धेनुं धेनूः इति भवति, धेनुः। धेनूः इति भवति। अस्तु, तत्र कृष्णार्जुन महोदय, मक्षिका मक्षिका मक्षिकाः, मक्षिकं मक्षिकां मक्षिकां मक्षिका मक्षिकाः एव, मक्षिकाः मक्षिकाः मक्षिकां मक्षिकाः। मक्षिका। गर्दभः, मल्लिकार्जुन महोदय, गर्दभः गर्दभाः गर्दभं गर्दभन्।
गर्दभान् गर्दवान् गर्दभान् कृष्णाञ्जनी भगिनी व्याघ्रः व्याघ्रः व्याघ्राः व्याघ्रं व्याघ्रान् कृष्णार्जुन महोदय अर्धोरुकम् अर्धोरुकम् काणि अर्धोरुकाणि अर्धोरुकम् अर्धोरुकाणि सत्यं समानं नपुंसकलिङ्गे तद् प्रथमा द्वितीय रूपाणि द्वितीयं समानम् समानम् अस्तु मल्लिकार्जुन महोदय माला माला मालाः मालां मालानि मालाः मालान् मालान् मालाः मालाः मला मालाः अच्छा मालाः मालां मालाः इति तर्हि भवानेव आरम्भं करोतु ऊरुकं कृष्ण मल्लिकार्जुन महोदय उरुकम् उरुकाणि ऊरुकं न ऊरुकं ऊरुकम् ऊरुकम् ऊरुकं ऊरुकाणि ऊरुकम् ऊरुकाणि समानं नपुंसकलिङ्गम् तत्र कृष्णाञ्जनी भगिनी गृहगोधिका गृहगोधिका गृहगोधिकाः गृहगोधिकां गृहगोधिकाः चोलः कृष्णार्जुन महोदय चोलः चोलाः चोलं चोलान् सम्यक् मल्लिकार्जुन महोदय शाटिका शाटिका शाटिकाः शाटिकां शाटिकाः सम्यक् कृष्णाञ्जनी भगिनी पादांशुकं पादांशुकं पादांशुकानि पादांशुकं पादांशुकानि सम्यक् कृष्णार्जुन महोदय शिरस्त्रं शिरस्त्राणि शिरस्त्रं शिरस्त्राणि सम्यक् मल्लिकार्जुन महोदय अन्तर्युतकम् अन्तर्युतकानि अन्तर्युतकम् अन्तर्युतकानि सम्यक् इदानीं किं कुर्मः तत्र इतोपि रूपद्वयं योजयामः यत् मल्लिकार्जुन महोदय उक्तवान् छात्रेण छात्रैः तृतीय रूपं तत्र योजयामः एकवचने बहुवचने कथं युतकं युतकानि युतकं युतकानि युतकेन युतकैः इति युतकं तस्य रूपाणि भवन्ति अस्तु वा पुनः युतकं युतकानि पुनः युतकं युतकानि युतकेन युतकैः इति भवति अस्तु वा कृष्णार्जुनी भगिनी शुनकः शुनकः शुनकाः शुनकं शुनकान् शुनकेन शुनकैः उत्तमं वयं षड् रूपाणि वदामः तथा अस्तु वा कृष्णार्जुन महोदय पिपीलिका पिपीलिका पिपीलिकाः पिपीलिकां पिपीलिकाः पिपीलि सीतया सीतया पिपीलिकया पिपीलिकयैः पिपीलकाभिः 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 भिः इति योजयामः तावदेव पिपीलकाभिः पिपीलिकाभिः मल्लिकार्जुन गजः गजः गजाः गजं गजान् गजेन गजैः सम्यक् कृष्णाञ्जनी सिंहः सिंहः सिंहाः सिंहं सिंहान् सिंहेन सिंहैः सम्यक् कृष्णार्जुन महोदय धेनुः धेनुः धेनवः धेनुं धेनु धेनुः धेनुः धेन्वा इति भवति भवान् मा धेन्वा धेनुभिः धेनुभिः धेन्वा धेन्वा धेनुभिः धेनुभिः सम्यक्
मल्लिकार्जुन महोदय मक्षिका मक्षिका मक्षिकाः मक्षिकां मक्षिकाः मक्षिकेन न मक्षिकया मक्षिकया मक्षिकभिः मक्षिकाभिः मक्षिकाभिः मक्षिका मक्षिकया अस्ति हाँ मक्षिका इति अस्ति आकारान्त भिः इति स्त्रीलिङ्गं योजयामः हाँ भिः इति योजयामः तावदेव मक्षिकाभिः मक्षिकया मक्षिकाभिः कृष्णाञ्जलि भगिनी माला क्षम्यतां गर्दभः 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 गर्दभाः गर्दभं गर्दभान् गर्दभेन गर्दभैः गर्दभेण गर्दभेण नकारः टाटा ढाढाण गर्दभेण गर्दभैः गर्दभैः न क्षम्यतां क्षम्यतां तत्र न भवति गर्दभः गर्दभेन गर्दभेन एव सम्यक् गर्दभेन नकार नकारः तात तात अहं गर्दभेन गर्दभैः तथा रूपाणि भवन्ति भवन्तः कुर्वन्तु तत्र केवलम् अभ्यासार्थं कृतवान् एवमेव तत्र षष्ठीविभक्तिरूपाणि अपि भवन्ति युतकस्य युतकां युतकानाम् इति शुनकः शुनकानां पिपीलिका पिपीलिकायाः पिपीलिका पिपीलिकानां तत्र नाम सामान्यतया नाम इति योजयामः बहुवचने षष्ठीविभक्ति अनन्तरं तथैव सप्तमी तत्र युतके युतकेषु शुनके शुनकेषु पिपीलिकायां पिपीलिकासु तत्र तथा भवति तत्र चतुर्थी पञ्चमी इदानीं न आवश्यकं तत्र केवलं प्रथमा द्वितीया तृतीया अनन्तरं तत्र षष्ठी सप्तमी चतुर्थी निमित्तं वयं किमर्थं न आवश्यकं चतुर्थी पञ्चमी किमर्थं न सो चतुर्थी निमित्तं किं कुर्मः षष्ठी अस्ति किल षष्ठी योजयित्वा षष्ठी प्लस कृते इति वदामः उदाहरणं शुनकस्य कृते तत्र चतुर्थी भवति कृते इति योजयामः सो तर्हि षष्ठी विभक्तिरूपं जानीमः कृते इति योजयामः तत्र कृते इति पदं कृते इति तत् पदं योजयामः चतुर्थी अर्थः भवति तत् चतुर्थी पदस्य चतुर्थी विभक्त्यन्त चतुर्थी विभक्त्यन्त पदस्य अर्थः भवति षष्ठी रूपं प्लस कृते योजयामः चतुर्थी रूपस्य अर्थः भवति तत्र पञ्चमी निमित्तं वयं तो जानीमः ता तः इति अस्ति सो तत्र तः इति योजयामः परन्तु तत्र तः इति योजयामश्चेत् तत्र बहुवचनं न अपेक्षितं केवलम् एकवचनमेव इत्युक्ते उदाहरणं भवान् तत्र बैंक ऑफ अमेरिका गच्छति किंचित धनं ततः प्राप्नोति अनन्तरं वेल्स फार्गो बैंक गच्छति ततः किंचित धनं प्राप्नोति अनन्तरं चेस बैंक गच्छति ततः किंचित बैंक धनं प्राप्नोति भवान् तत्र बैंक त्रयात् तत्र प्राप्नोति भवान् किल तो तर्हि तत्र एकवचने अपि रूपं भवति बहुवचने अपि रूपं भवति तत्र विभक्तिरूपं परन्तु यदा तः इति योजयामः तर्हि तः इति योजयामश्चेत् तत्र विभक्ति भेदः न भवति इत्युक्ते क्षम्यतां वचनभेदः न भवति उदाहरणं भवान् वदति अहं एकस्मात् बैंक वित्तकोशात् धनं प्राप्तवान् इति अहं पञ्चभ्यः वित्तकोशेभ्यः धनं प्राप्तवान् इति तत्र यदि विभक्तिरूपं पञ्चमविभक्तिरूपं योजयति तत्र तु भेदः भवति एकवचने बहुवचने परन्तु तः इति योजयति तर्हि अहं वित्तकोशतः धनं प्राप्तवान् एकवचने अपि एकं वित्तकोशतः धनं प्राप्तवान्
वित्तकोशतः धनं प्राप्तवान् बहुवचने अपि चिन्ता नास्ति। अस्तु वा तथा भवति। अस्तु तर्हि एतत् किञ्चित् आफ् द टापिक् आसीत्। भवान् क्षम्यतां पुनः एकवारं वदतु महोदय। हा तत्र इदानीं कृष्णार्जुनमहोदय पृष्टवान्, अहम् उक्तवान् आसम् यत् वयं प्रथमा विभक्ति द्वितीया विभक्ति तृतीया विभक्ति षष्ठी सप्तमी च एवं पंचानां विभक्तीनां रूपाणि तत्र एकवचने बहुवचने इदानीम् अभ्यासं कृतवन्तः। तत्र पेज् नंबर 50 मध्ये यानि पदानि सन्ति तत्र चित्राणि सन्ति, चित्राणाम् अधः तत्र युतकं शुनकः इति तत्र अस्ति पेज् 50 मध्ये अभ्यासपुस्तके। पेज् 50 1 सेकेंड महोदय एकनिमिषम्। तर्हि तत्र तानि रूपाणि वयम् उक्तवन्तः। तदा कृष्णार्जुनमहोदय पृष्टवान् चतुर्थी पञ्चमी कुत्र इति। अहम् उक्तवान् चतुर्थी निमित्तं षष्ठी विभक्तिरूपं प्लस् कृते इति योजयामः इति। षष्ठी चतुर्थी विभक्तिरूपम् इत्युक्ते षष्ठी विभक्तिरूपं प्लस् कृते इति अन्यत् पदं तत्र योजयामः। तेन षष्ठी चतुर्थी विभक्तिरूपस्य अर्थः तत्र भवति। पञ्चमी विभक्तिनिमित्तं वयं तः इति योजयामः। परन्तु तः इति यदा योजयामः तत्र कश्चित् विशेषः। कः विशेषः? विभक्तिरूपं भवति पञ्चमी विभक्तिरूपं तत्र तु एकवचने रूपं भवति, पंचमी क्षम्यतां बहुवचने रूपं भवति, रूपभेदः तत्र अस्ति। परन्तु तः इति योजयामः तेन तत्र प्रथमाविभक्तौ क्षम्यताम् एकवचने अथवा बहुवचने एव रूपं समानं भवति इति उक्तवान्। अन्तिमवाक्यं न अवगतं महोदय। तः काशीतः अहम् आगच्छामि, तत् बहुवचने किं भवति? काशीतः आगच्छामि। बहुवचने न बहुवचनं नाम तत्र न तथा मा चिन्तयतु। उदाहरणं तत्र यदा रामायणसमये रामस्य राज्याभिषेकः अभवत् तदा वसिष्ठः किं कृतवान्? सः जनान् भिन्नेभ्यः तत्र भिन्नानि नगराणि प्रेषितवान्। सः नगराणि प्रति अथवा नदीः यत्र प्रवहन्ति तत्र प्रेषितवान्। ततः भवन्तः नद्याः जलं संगृह्य आगच्छन्तु। गंगा नदी ततः यमुना ततः सरस्वती ततः नर्मदा ततः एवं कावेरीतः भिन्नाभ्यः नदीभ्यः जलं ते आनीतवन्तः। तर्हि यदि वयं आनीतवन्तः सम्यक् वा? जलानि जलानि अथवा जलमपि पर्याप्तं, तत्र चिन्ता नास्ति, जलम् आनीतवन्तः। अस्तु वा? तर्हि वयं विभक्तिरूपं तत्र योजयामः। तत्र किं भवति? उदाहरणम् एका एव नदी, ततः एव कावेरी उदाहरणं, ततः एव जलम् आनीतवन्तः इति चिन्तयामः। तत्र किं वदामः? कावेर्याः जलम् आनीतवन्तः इति पञ्चमी रूपम् एकवचने। इदानीं न केवलं कावेरीतः तत्र कृष्णा गोदावरी इतोपि नदीद्वयं तत्र योजयामः। तत्र बहुवचनं भवति। तत्र किं वदामः? नदीभ्यः कावेरी गोदावरी कृष्णा इत्यादिभ्यः नदीभ्यः इति पञ्चमी बहुवचने जलम् आनीतवन्तः इति वदामः। अहम् इदानीं कृष्णार्जुनमहोदयम् उक्तवान् शार्ट्कट्। अत्र शार्ट्कट् नाम प्राथमिकसम्भाषणसमये
तः इति योजयामः पञ्चमी अर्थे। तेन किं भवति? नदीतः इति वदामः। सो तत्र तत्र तु एकवचने अपि नदीतः, बहुवचने अपि नदीतः एव। तत्र तु भेदः न भवति, तः इति योजयामः। सो तत्र 5 नद्यः भवन्तु, 100 नद्यः भवन्तु, नदीतः जलम् आनीतवन्तः इति। सो परन्तु तत् कथं वदामः? एवं वदामः, तत्र जनाः भिन्नाः नदीः गतवन्तः इत्युक्ते नदीः द्वितीय बहुवचने जनाः भिन्नाः नदीः गतवन्तः, नदीतः जलम् आनीतवन्तः इति, तावदेव। तेन किं भवति? नदीतः वदामः इत्युक्ते एका एव नदीतः न, भिन्नाभ्यः नदीभ्यः जलम् आनीतवन्तः इति अर्थः भवति। अस्तु, तर्हि चतुर्थी निमित्तं षष्ठी तेन सह, षष्ठी रूपं तेन सह कृत इति योजयामः। पञ्चमी निमित्तं तः इति योजयामः। अस्तु वा? केवलं तः इति यदा योजयामः तत्र तु वचनभेदः न भवति, रूपे समानं रूपं, एकमेव रूपं। रामः रामतः इत्येव भवति, सीता सीतातः, जानकी जानकीतः, वाहनं वाहनतः इति। एकवचने अपि तदेव रूपं, बहुवचने अपि तदेव रूपम्। अस्तु, वयम् अग्रे सरामः। तर्हि तत्र वयं गतसप्ताहे अहम् उक्तवान् आसम्, तत्र भवन्तः 19 पर्यन्तं पठन्तु, तत्र अभ्यासं कुर्वन्तु इति, किल? कृतवन्तः वा सर्वे? आम्, अहं न कृतवती अहं न कृतवती महोदय। अहं गतवासरे अपि न आगतवती, अहं प्रवासार्थं गतवती। अस्तु अस्तु, तत्र गृहपाठः तु करणीयः। वर्गम् आगच्छन्तु मा आगच्छन्तु चिन्ता नास्ति, परन्तु रेकार्डिङ्ग् पश्यन्तु। रेकार्डिङ्ग् मध्ये अहम् उक्तवान् किल, वीडियो मध्ये अहं योजयामि इति, गृहपाठः कः इति। उदाहरणार्थं तत्र एकक्षणं दर्शयामि किम् इति, कथम् इति दर्शयामि। वाट्सप् ग्रूप् मध्ये अपि अहं करोमि महोदय। वाट्सप् ग्रूप् मध्ये अस्ति, तद् भिन्नं। तत्र गतसप्ताहे किल तदा वयं तद् अभवत्। अहं गतवासरे गल्फ् आफ् मेक्सिको गतवती महोदय। गृहम् आगत्य मम गृहे अपि गल्फ् आफ् मेक्सिको आगच्छति। My house flooded with water महोदय। ओ एवं। Now it takes 2 months to fix everything. अय्यय्यो, तथा भवतु वा? अत्र अहं दर्शयामि, भवन्तः किं कुर्वन्तु, यदा पश्यन्ति तत्र यूट्यूब् मध्ये एव पश्यन्तु। लैपटॉप भवतु अथवा भवतां फोन् भवतु, यूट्यूब् ऐप् द्वारा एव पश्यन्तु। एतत् गतसप्ताहस्य अस्ति। सो प्रायः तत्र डेट् किञ्चित् आफ् अस्ति। इट् शुड् बि थर्स्डे फेब्रुवरी 29 इति आवश्यकम्। अत्र अहं प्रारम्भं कृतवती। एकक्षणं प्रारम्भं कृतवती महोदय। एकक्षणं भगिनि, एकक्षणं। तत्र भवन्तः द्रष्टुं शक्नुवन्ति वा एतद्? आम् आम् महोदय। ओके, सो अत्र किं कुर्वन्तु भवन्तः, अत्र टाइटल भवति, वीडियो भवति, वीडियो अधः टाइटल भवति। अत्र टाइटल भवन्तः द्रष्टुं शक्नुवन्ति किल, अत्र टाइटल, एतत् टाइटल अस्ति। टाइटल अधः अत्र वदति, अत्र किञ्चित् डिस्क्रिप्शन भवति। अत्र मोर इति अस्ति किल, इफ् यू क्लिक ऑन मोर, अनन्तरं अत्र लिखितमस्ति तत्र फेब्रुवरी 29 वर्गे पठिताः चर्चिताः वा अंशाः इति। अस्तु, एकैकः एतत् पठामः, तेन वयम् अवगच्छामः तत्र किं भवति इति। अस्तु वा?
अस्तु महोदय। तत्र कृष्णाञ्जने भगिनी भवती पठतु February 29th पठामि। अत्र अस्ति किल प्रथमांशः कः You want me to read from here? yes exactly what we are looking at right ततः अभ्यासपुस्तके पूर्वं पुस्तके पूर्वं गृहपाठरूपेण सूचिताम् अंशानां परिशीलनं. We revised the topics which were covered in the last न week. अनुवादः मास्तु अनुवादः Oh, मास्तु अनुवादः नावश्यकः भवती केवलं पठतु अस्तु तत्र मल्लिकार्जुन महोदय द्वितीयम् अंशं पठतु नूतनतया परिशीलिताः अंशाः यदा तदा संख्यानां लिङ्गभेदः रामेण सीतायाः जानक्याः वाहनेन इत्येषां रूपाणाम् अभ्यासः कथम् इत्येतस्य प्रश्नस्य पुनरभ्यासः च सः कथम् इति एकः प्रश्नवाचकशब्दः तस्य पुनरभ्यासः सम्यक् अनन्तरं तत्र राधा भगिनी भवती पठतु सः राम सः विना इत्येतस्य पदद्वयस्य योगे रामेण सीतायाः जानक्याः वाहनेन इत्येतानि रूपाणि भवन्ति इति एतस्य पाठ्यांशस्य अभ्यासः सम्यक् गृहपाठः। तर्जनी भगिनी भवती पठतु गृहपाठः ततः गृहपाठः नूतनतया परिशीलितान् पाठ्यांशान् पठन्तु तत्रत्यान् अभ्यासान् समापयन्तु च अनन्तरं यदा तदा एतत् पदद्वयम् उपयुज्य न्यूनातिन्यूनं वाक्यत्रयं वदन्तु लिखन्तु च न्यूनातिन्यूनं क्लीस्ट् इति अर्थः अस्तु वा कृष्णार्जुन महोदय एकः एकं त्रयः तिस्रः त्रीणि चत्वारः चतस्रः चत्वारि एतानि नव संख्यासूचकानि पदानि उपयुज्य नव वाक्यानि वदन्तु लिखन्तु च सम्यक् पुनः तत्र मल्लिकार्जुन महोदय रामेण सीतयाः जानक्याः वाहनेन एतादृशानि रूपाणि साधनसूचकानि पदानि उपयुज्य प्रतिरूपं वाक्यद्वयं वदन्तु लिखन्तु च अत्र तु साधनसूचकानि इति लिखितवान् रामेण सीतायाः जानक्याः वाहनेन तु उदाहरणेन अस्ति रूपाणि तत् रामेण इति साधकं न भवति भवितुम् अर्हति परन्तु तथा न भवति चषकः चषकेण बालकः जलं पिबति सीतायाः इति अस्ति तत्र तु उदाहरणं क्षम्यतां तत्र तु किं लिखितवान् मेड मिस्टेक् तत्र सीतायाः नास्ति सीतया इति एवं दोषः मम चिन्ता अस्ति अनन्तरं करेक्ट् सीतया छुरिकया माता कर्तयति किमपि लेखन्या बालकः लिखति वाहनेन पुरुषः गच्छति तथा लिखन्तु इति अस्तु वा सम्यक् सो एवम् अत्र इत्युक्ते भवन्तः यूट्यूब् गत्वा यूट्यूब् रेकार्डिङ्ग् पश्यन्ति रेकार्डिङ्ग् मध्ये डिस्क्रिप्शन् मध्ये एतद् किञ्चित् इतोपि विवरणम् अधिकं भवति तत्र वाट्साप् मध्ये तु केवलं एतत् कुर्वन्तु इति तदपि आङ्ग्लभाषया वयं शीघ्रं प्रेषयामः परन्तु एतत् पठन्ति चेत् इतोपि किञ्चित् अधिकं भवन्तः अवगन्तुं शक्नुवन्ति तदर्थमेव प्रतिवारं यदा अहं रेकार्डिङ्ग् प्रेषयामि तदा भवन्तः तत् रेकार्डिङ्ग् लैपटॉप अथवा
फोन भवतु परन्तु यूट्यूब ऐप मध्ये पश्यन्तु तेन डिस्क्रिप्शन गत्वा मोर इति भवति तत्र क्लिक कुर्वन्ति चेत् अद्य किं किं न केवलं तत्र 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 तु लिमिट् अस्ति how much text can be there in the description 5000 characters तथापि गत सप्ताहस्य इत्युक्ते न केवलं गत सप्ताहस्य तत्पूर्वतन सप्ताहस्य अपि तत्र भवति उदाहरणं in that particular video तत्र 29th video तत्र 29th किं जातं 22nd पूर्वतन सप्ताहे किं जातं अनन्तरं 15th February किं जातं सर्वं लिखितमस्ति तत्र of course तत्र यदा संगृहीतं भवति I had to cut the last one out तत्र प्रायः सप्ताहत्रयस्य अथवा वर्गत्रयस्य चतुष्टयस्य तत्र भवति तेन यदि भवन्तः पूर्वं न पठितवन्तः अधुनापि पठितुं शक्नुवन्ति सो कृपया पठन्तु तत्र सम्यक् भवति महोदय गृहकार्यं कृत्वा वाट्सप् मध्ये प्रेषितं वा न आवश्यकं तद् भवतां कृते होम्वर्क् इस् लैक् ए वैयक्तिक साधना भवन्तः कुर्वन्तु सम्यक् वा दोषाः सन्ति वा कथं जानीयं तथा अवगन्तुम् इच्छन्ति चेत् सूचयन्तु तत्र तदा वयं वदामः मीन् प्रथमं तु भवन्तः चिन्तयन्ति अस्तु मम अत्र दोषः अस्ति वा न वा ज्ञातुम् इच्छन्ति चेत् प्रेषयन्तु चिन्ता नास्ति अस्तु महोदय गृहपाठ यत्र किमर्थम् इत्युक्ते तत्र किं भवति इदानीं नो चेत् वयं सहपाठकाः एव परिशीलनं कृत्वा आमां कर्तुं शक्नुमः निश्चयेन तदपि सम्यक् एव मीन् तदेव करणीयं उदाहरणं भवति वाट्साप् मध्ये तु सर्वाः सङ्ख्याः तत्र अस्ति इन्फर्मेशन् गच्छति चेत् just click on somebody's number hey namaste aham radha S1 वर्गे अस्मि तत्र मम प्रश्नः अस्ति कृपया साहाय्यं करोतु इति सः जनः वदेत् तत्र अनन्तरं भवती यदा किमपि प्रेषयति सैन् करोतु राधा इति तदा सः जनः जानाति ओ एषा राधा इति नो चेत् तत्र कः लिखति इति कदाचित् न जानाति किल तदर्थमेव अस्तु तर्हि एतावत्पर्यन्तं 19 सेक्षन्स् 1 to 19 तावत्पर्यन्तं वयं पठितवन्तः इदानीं किञ्चित् अग्रे सरामः तत्र पूर्वं वयं पठितवन्तः तत्र सप्ताहः इति भवति सप्ताहे कति दिनानि 7 दिनानि सप्ताहे 7 दिनानि सन्ति तानि दिनानि कानि रविवासरः सोमवासरः भानुवासरः सोमवासरः मङ्गलवासरः बुधवासरः गुरुवासरः शुक्रवासरः शनिवासरः इति वदामः अनन्तरं तत्र अन्यानि पदानि सन्ति उदाहरणम् अद्य कः वासरः अद्य गुरुवासरः श्वः कः वासरः भविष्यति श्वः बुधवासरः श्वः शुक्रवासरः अद्य गुरुवासरः श्वः शुक्रवासरः ह्यः कः वासरः आसीत् एकः प्रश्नः अस्ति बुधवासरः भौमवासरः इति उक्तवान् न भौम बुधवासरः मे बी ट्यूस्डे मंगलवासरः भौमवासरः सो एवं कुर्मः सत्यं एतेषां वासराणाम् अन्यानि नामानि अपि सन्ति परन्तु प्राथमिकसम्भाषणसमये वयं भानुवासरः सोमवासरः मङ्गलवासरः बुधवासरः गुरुवासरः शुक्रवासरः शनिवासरः इत्येव वदामः अस्तु अन्यानि नामानि तत्र स्युः
किमर्थम् एतानि नामानि? किमर्थम् इत्युक्ते एतानि नामानि अस्माकं प्रादेशिकभाषासु अपि सन्ति। हिंदी भाषया मंगलवार, बुधवार, गुरुवार इत्येव वदन्ति ते, अस्तु वा? अनन्तरं न केवलं हिंदी भाषी जनाः तथा वदन्ति, परन्तु कर्नाटके अपि भानुवार, सोमवार, मंगलवार इत्युक्ते समानमस्ति तत्। तदर्थमेव तानि नामानि अपि संस्कृतपदानि एव। केवलं तत्र वार इति तत्र वदन्ति, परन्तु वासरः इति वयं वदामः। तत्र प्रश्नः आगच्छति, तर्हि वारम् इत्युक्ते किम् इति। तत् भिन्नं। संस्कृतभाषायां वारम् इत्युक्ते, उदाहरणम्, अहं बहुवारं वदामि गृहपाठं कुर्वन्तु इति, परन्तु भवन्तः न शृण्वन्ति। वारम्, एकवारं, द्विवारं, त्रिवारं, चतुर्वारं, बहुवारं। वारं नाम कति तत्र प्रतिवारं यदा क्रियते तत्र वारमिति तत्र भवति। वासरः इति पुल्लिङ्गशब्दः, रामः इव। वारमिति तत्र तु वाहनम् इव, नपुंसकलिङ्गशब्दः। वासरः इति भवति, तत्तु दिनं सूचयति। यथा भानुवासरः, सोमवासरः इति। अवगतं? वारं, वासरः इति भेदः संस्कृतभाषायाम्। अस्तु, तर्हि अद्य, श्वः, ह्यः तद् वयं ज्ञातवन्तः। श्वः अनन्तरं परश्वः इति भवति, अनन्तरं प्रपरश्वः इति भवति। तथैव अद्य, ह्यः इति भवति, परह्यः इति भवति, प्रपरह्यः इति भवति। एवं 7 दिनानि तत्र। एवं उदाहरणम् अत्र एवं चिन्तयामः, अद्य इति चिन्तयामः, ह्यः, क्षम्यताम्, अद्य, ह्यः, परह्यः, प्रपरह्यः, अद्य, श्वः, परश्वः, प्रपरश्वः, एवं भवति। अस्तु वा? अद्य इति मध्ये तिष्ठति, +3 -3 आहत्य 7 दिनानि, तथा। अस्तु वा? अद्य इत्युक्ते अद्य इति भवति, परन्तु अद्य सः अध्यक्षः बैडेन् महोदयः भाषणं करोति। तर्हि भाषणात् परं फाक्स् न्यूस् भवतु अथवा CNN भवतु इत्यादि वार्ता जनाः ते किं कुर्वन्ति? विश्लेषणं कुर्वन्ति। प्रश्नः भवति, अद्यतनं भाषणं कथमासीत् इति। अद्य भाषणम् आसीत्, अद्यतनं भाषणं कथमासीत् इति। उदाहरणं, गृहे प्रतिदिनं अस्माकं बालाः सन्ति, विशेषतया टीनेज् बालाः, ते पृच्छन्ति, किम् अस्ति खादितम्, अद्यतनं भोजनं किम् इति। तत्र अद्य किं पक्ववती तदपि पृच्छन्ति, अथवा अद्यतनं भोजनं कथमस्ति इत्यादिकम्। अथवा वयं यदा बालः शालातः आगच्छति पृच्छामः, हे अद्यतनं दिनं कथमासीत्, तत्र अद्यतनं शाला कथमासीत्, अद्य शाला कथमासीत्, अथवा इत्यादिकं वयं पृच्छामः। अथवा तत्र वार्तापत्रिका भवति, अद्यतनवार्तापत्रिकां पठितवान् वा इति, अथवा अद्यतनवार्तां श्रुतवान् वा इति। अद्यतन इति तत्र योजयामः। तथैव श्वस्थना इति, तना इति तत्र यथा 2 3 इति वयं पूर्वं सफिक्स् रूपेण योजितवन्तः, तथा तन इति सफिक्स् रूपेण योजयामः। अद्य अद्यतन, श्वः श्वस्तना, श्वस् सकारः तत्र, श्वस्तना, ह्यः ह्यस्तना इति भवति। अस्तु वा? इदानीम् एवं कुर्मः, वयं अद्यतन, श्वस्थन, ह्यस्तन एकैकवाक्यं वदामः।
शीघ्रं वदन्ति वा? कोऽपि वदतु। कः वदति? अहं वदामि। अस्तु। अद्यतन शीतलं किञ्चित् किञ्चित् गतवान्। हा न न तत्र तु भवान् अद्य अद्यतनं वातावरणं सम्यक् नास्ति अथवा अद्यतनं वातावरणम् इति तत्र अद्यतन आङ्ग्लभाषायां तु वातावरणं सम्यक् अस्ति। सम्यक् अस्ति। अद्यतनं वातावरणं सम्यक् अस्ति। सम्यक् अस्ति। अद्यतनं वातावरणम् अथवा अद्यतनं वातावरणम् इति एकमेव पदम्। अद्यतनं वातावरणम् इति पदद्वयम्, अद्यतनं वातावरणम् इति एकमेव पदम्। अन्य कोऽपि वदतु। अद्यतनं तत्र अद्य इति दकारः अल्पप्राणः, महाप्राणः। अद्यतनकार्यं समाप्तम्। अद्यतनकार्यं समापितवान्। उत्तमम्। कृष्णार्जुन महोदयः उत्तमः जनः। अद्यतनकार्यम् अद्यैव कृतवान्। कृष्णाञ्जनी भगिनी। ह्यस्तन तनं वृष्टिः अभवत्। ह्यः वृष्टिः अभवत्। ह्यः वृष्टिः अभवत्। ह्यस्तनवृष्टिः, yesterday's rain, तद् भिन्नं। ह्यस्तनवृष्टिः महती आसीत्। If we have to say it has been raining since yesterday, तद् भिन्नं। तत्तु ह्यः आरभ्य इति वयं पठितवन्तः पूर्वं। ह्यः आरभ्य वृष्टिः इति तद् भिन्नं। आरभ्य तत्र भवति। ह्यः आरभ्य अस्माकं नगरे वृष्टिः, अस्माकं प्रदेशे वृष्टिः, अस्माकं राज्ये वृष्टिः तथा। उदाहरणं सामान्यतया नवंबर मासतः आरभ्य अमेरिकादेशे शैत्यकालः भवति। अनन्तरं सामान्यतया मे मासतः आरभ्य ग्रीष्मकालः भवति तथा। अस्तु वा राधा भगिनी? ह्यस्तन, अद्यतन, श्वस्तन किमपि एकम्। ह्यस्तनदिनं बहु व्यस्ता भवति। तत्र तु न भवति। तत्र तु ह्यः व्यस्ता अभवम् इत्येव वदामः। सारी महोदय, क्षम्यताम्, कन्फ्यूस्ड्। ओके, श्वस्तनदिनम् अहं बहु व्यस्ता भवामि। न तत्रापि श्वः व्यस्ता भवामि। तत्र ह्यः श्वः ह्यस्तन श्वस्तन तत्र भेदः कः? उदाहरणं ह्यः बुधवासरः आसीत्। ह्यस्तनकार्याणि अधिकानि आसन् अथवा ह्यस्तनकार्याणि क्लिष्टकराणि आसन्। ह्यस्तनकार्याणि क्लिष्टकराणि इत्युक्ते सुलभानि न आसन्। यत्किमपि कार्यं कार्यालये भवतु अन्यत्र भवतु, ह्यस्तनकार्याणि अधिकानि आसन् अथवा ह्यस्तनकार्याणि क्लिष्टकराणि आसन्। ह्यस्तनकार्याणि अहं न समापितवती यथा कृष्णार्जुनमहोदय उक्तवान् तथा वक्तव्यम्। तत्र तु तथैव श्वः शुक्रवासरः। श्वस्तनकार्यं किं भवति न जानामि। श्वस्तनकार्यं किम् अहं न जानामि। श्वः एव जानामि इति तत्र तथा। अवगच्छन्ति वा?
स्वस्तनम् अपि सम्यक् वा? न न तत्र तदेव उक्तवान् यदि भवती तत्र पदद्वयं करोति तर्हि विशेषणविशेष्य भावः इत्युक्ते श्वस्तनकार्यम् इति एकमेव पदम् अथवा श्वस्तनं कार्यं तथा वक्तव्यं। यदि कार्याणि इति वदति श्वस्तनानि कार्याणि तथा वक्तव्यं भवति। किञ्चित् कष्टम् अनुभवन्ति, तदर्थमेव एकमेव पदं भवतु, श्वस्तनकार्याणि। श्वस्तनकार्याणि कानि अहं न जानामि, अथवा श्वस्तनकार्यं किम् अहं न जानामि, तथा। श्वः शिवरात्रिः, तदर्थे श्वस्तनकार्याणि बहवः सन्ति। श्वस्तानि कार्याणि बहूनि भवन्ति, बहूनि बहु इति तत्र विशेषणपदं। यदि पुल्लिङ्गे भवति बहवः यथा गुरवः, बहुः गुरुः, बहवः गुरवः तथा भवति। यदि तत्र स्त्रीलिङ्गे भवति बह्वी इति भवति, बह्व्यः बह्व्यः किं वदामः, श्वस्तनकार्यक्रमे बह्व्यः महिलाः आगच्छेयुः इति, अनेकाः महिलाः आगच्छेयुः इति। अथवा श्वः श्वस्तने कार्यक्रमे तत्र किं वदामः, बहूनि श्वस्तनकार्यक्रमार्थं बहूनि पुष्पाणि अपेक्षितानि, आवश्यकानि तथा किमपि। अस्तु, तर्जनी भगिनी भवती एकं करोतु, एकं वाक्यं। श्वः वयं सङ्ग्रहणालये श्वः गमिष्यामः। अस्तु, श्वस्तन इति I don't know. तत्र तदेव श्वस्तन तना इति योजयतु। उदाहरणं, भवत्याः बालाः आगच्छन्ति, पृच्छन्ति, मातः श्वस्तनकार्यक्रमः कः? तदा भवती वदति, वयं सर्वे वस्तुसङ्ग्रहालयं गच्छामः, म्यूसियं गच्छामः, प्राणिसङ्ग्रहालयं गच्छामः, ज़ू गच्छामः तथा। अस्तु, श्वस्तनकार्यक्रमः कः इति। अवगच्छन्ति वा, अवगच्छति वा? तर्हि अस्मिन् सप्ताहे भवन्तः तत्र अद्य अद्यतन, ह्यः ह्यस्तन, श्वः श्वस्तन तत्र योजयन्तु। तत्र तना इति तत्र यथा आङ्ग्लभाषया अपास्ट्रफी एस् इति वदामः किल, टुडे टुडेस्, yesterday yesterdays, तथा तदेव तना इति योजयति, अन्यत् किमपि न। सः एव भेदः। अस्तु, परन्तु तत्र तु विशेषणं भवति। विशेषणम् इत्युक्ते किं? तत्र यत् उदाहरणं कार्यक्रमः इति अस्ति, अद्यतनः कार्यक्रमः। यदि पदद्वयं वदामः, अद्यतनः कार्यक्रमः, अहं कार्यक्रमं गच्छामि, तत्र वदन्तु। उदाहरणं, अद्य कार्यक्रमः भवति, अहं कार्यक्रमं गच्छामि। तत्र रूपं किं वदामः? अद्यतनं कार्यक्रमम्। अहम् अद्यतनं कार्यक्रमं गच्छामि। कार्यक्रमस्य नाम किं वदामः? अवार्ड् सेरेमनी योजयन्तु। अद्यतनं कार्यक्रमम्, अद्यतनस्य कार्यक्रमस्य नाम अवार्ड सेरेमनी। अस्तु वा? अवगतं? कार्यक्रमस्य एकः रूपं कार्यक्रमस्य इति भवति चेत् अद्यतनस्य कार्यक्रमस्य। तदर्थमेव अहं किं वदामि, तद् मा चिन्तयन्तु एव, तद् स्थाने एकमेव पदं भवति। तेन किं भवति?
अहम् अद्यतनकार्यक्रमम् इति एकमेव पदम्। अहम् अद्यतनकार्यक्रमं गच्छामि। अद्यतनकार्यक्रमस्य एकमेव पदं नाम अवार्ड् फङ्क्षन् किमपि अवगतम्? अद्यतनः कार्यक्रमः अहम् अद्यतनकार्यक्रमः इति एकमेव पदम्। अहम् अद्यतनकार्यक्रमं गच्छामि। अद्यतनकार्यक्रमस्य नाम अवार्ड् फङ्क्षन्। अद्यतनकार्यक्रमे अनेके जनाः भवन्ति। जनाः भवन्ति कार्यक्रमे। अस्तु, हाँ, तथा भवन्तः कुर्वन्तु। तथैव इतोपि पदद्वयं तत्र गत आगामि इति। तत्र गत आगामि इत्युक्ते गत इत्युक्ते गतं पूर्वम् अभवत् इति। आगामि इत्युक्ते न अभवत्, भवति इति, अग्रे भवति इति। तत्र उदाहरणं गतमासे फेब्रुवरी मासे अस्माकं वर्गस्य आरम्भः अभवत्। एतस्य वर्गस्य आरम्भः फेब्रुवरी 1 आसीत् किल, तत्र वर्गस्य आरम्भः अभवत्। गतमासे अस्माकं वर्गस्य आरम्भः अभवत्। एकमासः जातः इदानीं। गतमासे, गतवर्षे वृष्टिः न्यूना आसीत्। वृष्टिः रेन्स् न्यूना आसीत्। गतवर्षे अहं भारतं न गतवान्। गतवर्षे अहं तत्र कार्यालये बहु व्यस्तः आसम्। तथा वदन्तु गत इति योजयन्तु। एकं वाक्यं वदन्तु कुत्रापि। कृष्णार्जुन महोदय। गतमासे अहं न्यूयार्क् नगरं गतवान्। सम्यक्। कृष्णाञ्जनी भगिनी। गत शनिवासरे अहं देवालयं गतवती। सम्यक्। तर्जनी भगिनी। गतवर्षे वयं टेक्सास् राज्ये वसामः। गतवर्षे वयं टेक्सास् राज्ये उषितवन्तः इति। तत्र My kids are correcting me. उषितवन्तः। मल्लिकार्जुन महोदय। उषितवन्तः मन्ये महोदय। उषितवन्तः मन्ये। उषितवन्तः Lived there. इत्युक्ते भूतकाले वसति उषितवान् इति। ओके। मल्लिकार्जुन महोदय। गतजन्मस्य कर्माणि अद्यतनजन्म भुक्तवान्। गतकर्माणि अस्मान् अनुसरन्ति। अनुसरन्ति। गतकर्माणि अस्मान् अनुसरन्ति। गतकर्माणि इति एकमेव पदम्। राधा भगिनी। आगामी मासे अहं गतसंवत्सरे अहं त्रिवारं भारतं गतवती। गतसंवत्सरे अहं त्रिवारं भारतं गतवती। सम्यक्। तथैव आगामि इति। आगामि इत्युक्ते आगच्छति इति अर्थः। तत्र आगामि तत्रापि यथा तना, वयं तना इति आसीत्, तत्र तु सफिक्स् तथा उक्तवन्तः। अत्र किं भवति, गत अथवा आगामि प्रिफिक्स् भवति। योजयामः, तेन एकमेव पदं भवति। उदाहरणं गतमासे, यदि पदद्वयं कुर्मः गते मासे इति भवति तत्र। अस्तु वा? गते मासे, गते वर्षे, एवं तथा भवति। तदर्थमेव एकमेव पदं
गतमासे गतवर्षे इति एकमेव पदं तथैव आगामि इति तत्रापि एकमेव पदं भवति आगामि वर्षे अहं भारतं गमिष्यामि आगामि वर्षे तत्र नूतन अध्यक्षः इत्युक्ते बैडन् वा अथवा अन्यः तत्र किं भवति प्रमाणवचनस्वीकारः भवति तथा आगामि वर्षे सर्वत्र शुभं भवतु इति वयं प्रार्थयामहे तथा आगामि कृष्णार्जुन आगामि वर्षे अहं किमपि नूतनकार्यं करोमि किमपि नूतनकार्यं करोमि अस्तु नूतन तत्रापि तना इति अस्ति तर्जनी भगिनी किम् आगामि वर्षे वयं S2 वर्गे संस्कृतं पठिष्यामः सम्यक् सम्यक् कृष्णाञ्जनी आगामि वर्षे मम पुत्रः 12 कक्ष्यां पठिष्यति आगामि वर्षे मम पुत्रः 12 वर्गे अथवा 12 वर्गे पठिष्यति सम्यक् तत्र मल्लिकार्जुन महोदय आगामि वर्गे आरभ्यः आगतवती इति कृष्णा भगिनी उक्तवती न तत्र तु आरभ्य इत्युक्ते तः इति आवश्यकम् आगामि वर्गतः आरभ्य अथवा आगामि सप्ताहतः आरभ्य आगच्छामि इति आगामि वर्गः अपि सम्यक् एव आगामि वर्गतः आरभ्य निरन्तरम् आगच्छामि इति कृष्णा भगिनी सूचितवती अस्तु राधा भगिनी आगामि वर्गतः अहं निश्चयेन गृहकार्यं करोमि अस्तु सम्यक् पूर्वं करणीयं तदपि करोतु इदानीम् आरभ्य करोमि सम्यक् सम्यक् सो गत आगामि इति अस्ति तदपि भवन्तः अभ्यासं कुर्वन्तु गतम् इति आगामि इत्युक्ते इतोपि न अभवत् भवति इति अर्थः अनन्तरं तथैव तत्र यावत् तावत् इति पदद्वयं भवति तत्र यावत् तावत् सो यावत् तावत् तत्र तु किमस्ति क्वान्टिटेटिव् तत्र तोलनं भवति तत्र कियान् तत्र अस्ति तदनुगुणं भवति क्वान्टिटेटिव् तत्र तोलनं यावत् तावत् उदाहरणं यावत् जलं सागरे भवति तावत् जलं समुद्रे न भवति अथवा सागरः इत्युक्ते उदाहरणं हिन्दुमहासागरः पेसिफिक् महासागरः इत्यादि यावत् जलं पेसिफिक् सागरे अस्ति तावत् जलं गङ्गासमुद्रे नास्ति उदाहरणं गङ्गासमुद्रं गङ्गा नदी गच्छति किल तत्र कोल्कत्ता तदनन्तरं हुग्ली इत्यादि नदी अपि तत्र भवति तदनन्तरं गङ्गा समुद्रं सागरं तद् तेन सह स्वं योजयति गङ्गा प्रविशति गङ्गा सो गङ्गासागरे तत्र यावत् जलं न्यूनं जलमस्ति पेसिफिक् अथवा हिन्दुमहासागरस्य अपेक्षया तथा यावत् शैत्यं
तत्र अमेरिकादेशे अस्ति। अमेरिकादेशे भवति तावत् शैत्यं दक्षिणभारते न भवति। उत्तरभारते प्रायः भवति, दक्षिणभारते न भवति। यावत् तावत् इति अस्तु वा? अथवा यावत् धनं तत्र किं वदामः, बिल् गेट्स् महोदयस्य समीपे अस्ति तावत् धनं ट्रम्प् जनस्य समीपे नास्ति। यावत् तावत् तथा। कृष्णाञ्जन महोदय, यावत् तावत् यावत् संस्कृतज्ञानं भवतः समीपे अस्ति, मम समीपे नास्ति। तावत् संस्कृतज्ञानं मम समीपे नास्ति। अस्ति अस्ति अस्ति, तद् केवलं न आगच्छति बहिः तावदेव। इदानीं कृष्णाञ्जलि भगिनी। यावत् जनाः देशे अस्ति तावत् जनाः अमेरिका देशे नास्ति। तत्र अहं किम् उक्तवान्? तत्र यावत् तावत् इत्युक्ते सत्यं, परन्तु संख्यात्मकं नास्ति। तत्र गणना न कर्तुं न शक्नुमः। तत्र तु यावत् तावत् इत्युक्ते अमौण्ट् रूपेण वदामः तावदेव। तत्र यदि यत्र जनाः इत्युक्ते किम्, 1 2 3 इति गणनां कर्तुं शक्नुमः, तत्र न भवति। I was told yavat tavat is like jitna utna, so I kind of translated it that way. मीन् तत्र तु किञ्चित् भिन्नप्रकारेण वक्तव्यं भवति। अत्र तु वयं क्वाण्टिटेटिव् इत्युक्ते तत्र अमौण्ट् रूपेण वदामः। क्वाण्टिटी नाम तत् सत्यं, कौण्टिङ्ग् अपि तत्र भवति, परन्तु अत्र तु यत्र उदाहरणं सागरस्य जलं, समुद्रस्य जलं, तत्र वयं कौण्ट् कर्तुं न शक्नुमः किल। तत्र मास् भवति, परन्तु कौण्ट् न भवति। तथा यावत् तावत्। On that note, in the first example they have given here yavat vishalam, because when we are talking about vishalam, are they talking about area? तत्र तु किमस्ति? First example. यावत् विशालं यावत् तत्र तु विशालं नाम तत्र तु किं भवति? कर्णाटकं यावत् विशालं तन्नाम तत्र तस्य किं वदामः, अमौण्ट् आफ् एरिया इति भवति तत्र। तस्मिन् अर्थे यावत् तावत् इति भवति। इत्युक्ते ते किं कुर्वन्तः सन्ति? कर्णाटकस्य विशालत्वं, केरलस्य विशालत्वं तत्र ते तत्र तोलयन्ति। तत्र कर्णाटकं यावत् विशालम् अस्ति तावत् केरलं विशालं नास्ति, तथा भवति तत्। अवगतम्? तत्र I got the concept, but it's not. I'll have to work on it. I got the concept. सत्यं। तथैव उदाहरणं, यावत् कार्यं कृष्णार्जुनमहोदयः करोति तावत् कार्यम् अहं न करोमि। सः बहु कार्यं करोति इति अर्थः। तथा अवगतम्? तथैव अत्र उदाहरणम्, अन्यत् उदाहरणं, भीमस्य यावत् धैर्यम् अस्ति तावत् धैर्यं उत्तरकुमारस्य नास्ति। अन्येषाम् अस्ति प्रायः, उत्तरकुमारस्य नास्ति। तथैव सः यावत् वदति इत्युक्ते बहु वदति सः, तावत् अन्यः न वदति। तत्र इत्युक्ते एकरीत्या परिमाणात्मकम् इत्युक्ते कियत् अस्ति इति भवति। तत्रापि कौण्टिङ्ग्
तत्र न शक्यते इति अर्थः। इत्युक्ते एतावत् तत्र अस्ति, एतावत् तत्र नास्ति तथा वक्तुं यावत् तावत् इति तोलनं कुर्मः। अस्तु। तर्जनी भगिनी, यावत् तावत्। यावत् स्नेह मम पितृहृदये अस्ति तावत् कोऽपि न कर्तुं शक्नोति। अस्तु, यावत् मैत्रं मम पिता दर्शयति तावत् मैत्रम् अन्यः न दर्शयति इति दर्शयति। फ्रेंडशिप, मैत्रम्। अस्तु, मल्लिकार्जुन महोदय, यावत् तावत्। यावत् बलं हनुमानस्य अस्ति, हनुमतः इति भवति। हनुमतः अस्ति। हनुमतः तद् भिन्नं रूपम्। अच्छा, हनुमतः तदर्थमेव अस्ति, हनुमान् मास्तु आञ्जनेयः इति वदतु। आञ्जनेयस्य अस्ति तावत् बलं रावणस्य नास्ति। नास्ति। अस्तु, सम्यक्। राधा भगिनी, यावत् तावत्। महोदय, अत्र एतत् हनुमान् शब्दं भवान् शब्दमिव खलु? भवान्, भवन्तो, भवन्तः, भवन्तः। ओके, अत्र हनुमतः मन्ये किं विभक्ति भवति? षष्ठी, भवतः। ओहो, षष्ठी अस्ति किल, हनुमतः। अहं द्वितीय आगच्छति इति चिन्तयति। भवन् हनुमन्तं, भवन्तं। द्वितीय आगच्छति इति अहं चिन्तितवती। किमर्थं द्वितीय? द्वितीय विभक्ति किमर्थं? न, अत्र तु किमस्ति? दोषः एव, तद्दोषः तत्र एव। किमस्ति? बलम् इति अस्ति। बलम् इति अस्ति। बलं कस्य बलं? हनुमतः अथवा आञ्जनेयस्य बलम् इति। आम्, सम्यक् सम्यक् महोदय। कस्य बलम्? आञ्जनेयस्य बलम् इति। आञ्जनेयस्य बलं यावत् अस्ति तावत् बलं रावणस्य नास्ति। सम्यक् अवगतं महोदय। अस्तु, तर्हि शिवरात्रि कृते, श्वः शिवरात्रि कृते यावत् वालंटियर कार्यक्रमाणि मम मित्राणि कृतवन्तः तावत् अहं न कृतवती। यावत् शिवरात्रि निमित्तं यावत् कार्यं मम सख्यः कुर्वन्ति तावत् कार्यम् अहं न करोमि अथवा न कृतवती। अस्तु, सम्यक्। तथैव यथा तथा इति भवति। यावत् तावत् तत्र तु तत्र परिमाणात्मकम् इति उक्तवान्। तत्र यथा तथा तत्र तु गुणात्मकं भवति। गुणात्मकं नाम, उदाहरणं, यथा श्राव्या पचति तथा अहं न पचामि। श्राव्या इति राधा भगिन्याः पुत्री अस्ति। सा सम्यक् पचति। सा यथा श्राव्या पचति तथा अहं न पचामि। इत्युक्ते तत्र गुणात्मकतोलनं। यथा तथा, यथा माता सुब्बुलक्ष्मीः गायति तथा मम पुत्री न गायति। उदाहरणं तथा, यथा तथा। कृष्णाञ्जने भगिनी, यथा तथा। यथा मम पुत्रस्य क्रीडति तथा अहं न क्रीडामि। पुत्रस्य न, पुत्रा क्रीडति। यथा मम पुत्रः क्रीडति तथा अहं न क्रीडामि। अथवा तथा पुत्रस्य इति वक्तुम् इच्छति। यथा मम पुत्रस्य किं वदामः, चेष्टाः भवन्ति। चेष्टाः इत्युक्ते पुत्रः बीइंग नाटी, बहु करोति। यथा मम पुत्रस्य चेष्टाः
भवन्ति अथवा यथा मम पुत्रः चेष्टाः करोति तथा मम पुत्री न करोति। पुत्रः करोति, पुत्री तथा न करोति। मीन् सापि करोति परन्तु भिन्न प्रकारेण करोति इति अर्थः। अस्तु वा? मल्लिकार्जुन महोदय, यथा तथा यथा दुर्वासः क्रोधति तथा कोऽपि महर्षि न क्रोधति। दुर्वासः तत्र तु दुर्वासाः इति भवति। तत्र प्रथमा विभक्ति किञ्चित् भिन्न शब्दः। तत्र प्रथमा यथा रामः इति वदामः किल, प्रथमा विभक्ति एकवचनं, तथा दुर्वासाः इति भवन्ति। तत्र प्रथमा विभक्तौ दुर्वासाः इति भवन्ति। यथा अथवा दुर्वासमुनिः अथवा दुर्वास ऋषिः अथवा दुर्वासमुनिः, यथा दुर्वासमुनिः क्रुध्यति अथवा यथा दुर्वासमुनेः कोपः तथा अन्येषां न भवति। तथा तर्हि तर्जनी भगिनी, यथा तथा यथा मम पुत्र चेष्टा करोति तथा कोऽपि न कर्तुं शक्नोति। राधा भगिनी, यथा तथा यथा तथा। आं महोदय। यथा श्रीरामस्य गुणाः भवन्ति तथा कृष्णस्य गुणाः न भवन्ति। अस्तु, तथा वक्तुं शक्नुमः। यथा तथा इति। तथैव अपरं एकं पदं, तत्र स्म इति एकं पदमस्ति। स्म इति तत्र पदं यदा उदाहरणम् अस्माकं 12 पेज् हैण्डौट् अस्ति किल, पेज् 5 and 6, तत्र वर्तमानकाले रूपाणि सन्ति किल, पठति, क्रीडति, भवति, अस्ति इत्यादिकं। तत्र वयं ते तत्र वर्तमानकाल रूपं यदस्ति तेन सह स्म इति योजयामः। आटोमेटिकली किं भवति, तृतीयकालमस्ति किल, तस्य अर्थं ददाति। इत्युक्ते पठति स्म इति वदामः, पठितवान् इति अर्थः, भूतकालस्य अर्थं ददाति। गच्छति स्म इत्युक्ते भूतकालस्य गतवान् इति अर्थः तत्र भवति। अस्तु वा? सामान्यतया तत्र कश्चित् भेदः अपि वर्तते। भेदः कः? यदा अहं बालः आसं तदा अहं व्यायामं करोमि स्म, तदा करोमि स्म, अधुना न करोमि। यदा अहं युवकः आसं तदा अहं क्रिकेट् क्रीडामि स्म। यदा अहं कालेज् मध्ये पठामि स्म, कालेज् विश्वविद्यालये पठामि स्म, तदा द्विचक्रिकया गच्छामि स्म। द्विचक्रिकया गच्छामि स्म, स्म इति तत्र योजयामः। यदा एतस्य वर्गस्य आरम्भः अभवत् तदा अनेके जनाः वर्गे भवन्ति स्म। अधुना न्यूनाः एव भवन्ति, पूर्वम् अनेके जनाः, अधिकाः जनाः भवन्ति स्म, स्म इति तत्र योजयामः। अस्तु वा? शीघ्रम् एकमेकं वाक्यम् उक्त्वा समापयामः, समयः अपि जातः। कृष्णार्जुन महोदय, एकं वाक्यं स्म इति। उदाहरणं हिंट वर्ड वदामि। कोविड समयः जनाः
भीताः यदा कोविड यदा न यदा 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 मास्तु कोविड समये जनाः भीताः भवन्ति स्म कोविड समये जनाः भीताः भवन्ति स्म कृष्णाञ्जलि भगिनी स्म अहं ह्यः सूर्य नमस्कारं करोमि स्म। अहं यः करोमि स्म अस्तु तदा यदा अहं सूर्य नमस्कारं करोमि स्म तदा यदा तदा तत्र योजनीयं भवति तदा मम पुत्रः आगतवान् तथा किमपि अस्तु मल्लिकार्जुन महोदय मम मम माता पाकं करोति स्म पचति स्म पूर्वं मम माता पाकं करोति स्म अस्तु राधा भगिनी स्म पूर्वम् अहं नृत्यं करोमि स्म तर्जनी भगिनी स्म सा अस्माकं कृते साहाय्यं पृच्छति अस्तु तथा वा भवानेव वदतु स्म इति वदतु भवानेव वक्तव्यं तया एव वक्तव्यं वा अस्तु सम्यक् No, they are making very funny sentences and laughing out. किमस्ति फनी सेंटेंस किमस्ति वदतु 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 No. आयुर्वेद सम्बद्धम् अस्ति वदतु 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 आयुर्वेदे एकः किमपि मलनिष्कासन प्रक्रिया अस्ति तस्य सम्बन्धे अस्तु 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 पालकः किल पालकः तथैव चिन्तयति अस्तु स्म इति योजयित्वा वयं भूतकालस्य अर्थे वाक्यानि वदामः अस्तु वा सो अस्मिन् सप्ताहे भवन्तः अद्य यत् वयं पठितवन्तः तत्र तान् पाठ्यांशान् इत्युक्ते सेक्शन 20 सेक्शन 21 सेक्शन 22 सेक्शन 23 सेक्शन 24 तत् सर्वं पठन्तु अनन्तरं सेक्शन 25 अनन्तरं तत्र सेक्शन 25 अनन्तरं एकक्षणं सेक्शन 31 तद् कुर्वन्तु 31 अस्तु वा सो बेसिकली सेक्शन 25 and section 31 यदस्ति एकरीत्या तुमुन् अनन्तरं त्वा तुमुन् तत्र भवति बेसिकली कॉलम 5 and 6 अस्माकं 12 पेज हैंडआउट मध्ये अस्ति किल गत्वा गन्तुं पठित्वा पठितुं सो 25 मध्ये गत्वा पठित्वा इति भवति 30 यत्किमपि उक्तवान् इदानीं न स्मरामि सेक्शन तत्र तुमुन् गन्तुं पठितुम् इति भवति सो तद्वयमपि भवन्तः अस्मिन् सप्ताहे अभ्यासं कृत्वा आगच्छन्तु अस्तु वा अत्र मङ्गलश्लोकम् उक्त्वा समापयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति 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 शुभरात्रिः पुनः मिलामः धन्यवादः महोदय